గోవింద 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 సత్యం వద ధర్మంచరా అని ప్రార్థిస్తూ స్వామివారి దగ్గర శరణాగతికి అయి ఈరోజు 1వ కాండ 2వ పర్ణం 6వ పనస ప్రారంభిస్తున్నాము. వినే భక్తులు కూడా చాలా శ్రద్ధగా వింటే చాలా సుకృతం వస్తుంది అని. ఓం నమో వెంకటేశాయ. ధియం ధియం మనామహే మనామహే సుమృళీకామభిష్టయే సుమృళీకామితి సుమృళీకా అభిష్టయే వర్చోధా వర్చోధా యజ్ఞవాహసం వర్చోధామితి వర్చః యజ్ఞవాహసం సుపారా యజ్ఞవాహసమితి యజ్ఞవాహసం సుపారానః సుపారేతి సుపారా నో అసత్ అసద్వశే వశ ఇతి వశే ఏ దేవాః దేవా మనోజాతాః మనోజాతా మనోయుజః మనోజాతా ఇతి మనః జాతాః మనోయుజः సుదక్షాః మనోయుజ ఇతి మనః యుజః సుదక్షా దక్షపితారః సుదక్షా ఇతి సుదక్షాః దక్షపితారస్తే దక్షపితార ఇతి దక్షపితారః తేనః నః పాంతు పాంతు తేనః నోవంతు అవంతు తేభ్యః తేభ్యో నమః నమస్తేభ్యః తేభ్యః స్వాహా స్వాహాగ్నే అగ్నే త్వం సుజాగృహే జాగృహే వయం వయగంసు సుమందిషేమహి మందిషేమహి గోపాయ గోపాయనః స్వస్తయే స్వస్తయే ప్రబుధే ప్రబుధే నః ప్రబుధ ఇతి ప్రబుధే నః పునః పునర్దదః దద ఇతి దదః త్వమగ్నే అగ్నే ప్రతపాః ప్రతపాసి ప్రతపా ఇతి ప్రతపాః అసి దేవః దేవా ఆమర్త్యేషు మర్త్యేష్వా ఏత్యా త్వం యజ్ఞేషు యజ్ఞేష్వేభ్యః ఏభ్యః విశ్వే దేవాః దేవా అభిమాం మామా అవవృత్రన్ అవవృత్రన్ భూషా భూషా సంజ్ఞా సంజ్ఞా సోమః సోమో రాధసా రాధసా దేవః దేవः సవితా సవితా వసోః వసోర్వసుధావా వసుధావారాస్స వసుధావేతి వసుధావా రాసేయతే యత్సోమా సోమా ఆభూయః భూయో భర భరమా మా ప్రణన్ ప్రణన్ పూర్త్యా పూర్త్యా
वि विराधि राधिमा माहम् अहमायुषा आयुषा चन्द्रम् चन्द्रमसि असि मम मम भोगाय भोगाय भव भव वस्त्रम् वस्त्रमसि असि मम मम भोगाय भोगाय भव भवोस्रा उस्रासि असि मम मम भोगाय भोगाय भव भव हयः हयोसि असि मम मम भोगाय भोगाय भव भव छागः छागोसि असि मम मम भोगाय भोगाय भव भव मेषः मेषोसि असि मम मम भोगाय भोगाय भव भव वायवे वायवे त्वा वरुणाय वरुणाय त्वा निरृत्यै निरृत्यै त्वा निरृत्यै रुद्राय रुद्राय त्वा देवी देवीरापः आपो अपा अपान्नपाद्यः य ऊर्मिः ऊर्मिर्हविष्यः हविष्य इन्द्रियावान् इन्द्रियावान् मदिन्दमः इन्द्रियावानिति इन्द्रियावान् मदिन्दमस्तम् तम्बः ओमा माव अवक्रमिषम् क्रमिषमच्छिन्नम् अच्छिन्नम् तन्तुम् तन्तुम् पृथिव्या अणुगेशम् गेशम् भद्रादभि अभिश्रेयः श्रेयः प्रेहि बृहस्पतिः बृहस्पतिः पुरहेता ते पुरहेतेति पुरः एता ते अस्तु अस्त्वथा अथेः ईमव अवस्य शवरे वर पृथिव्या पृथिव्या आरे आरे शत्रून् शत्रून् गृणुहि गृणुहि सर्ववीरः सर्ववीर सर्ववीर इति सर्ववीरः एदम् इदमजन्म अजन्म देवयजनम् देवयजनम् पृथिव्याः देवयजनमिति देवयजनम् पृथिव्या विश्वे विश्वे देवाः देवायत् यदजुषन्त अजुषन्त पूर्वे पूर्वरिक्सामाभ्याम् रिक्सामाभ्यायजुषा रिक्सामाभ्यामित्रिक्सामाभ्याम् यजुषा सन्तरन्तः सन्तरन्तो रायः सन्तरन्त इति सन्तरन्तः रायस्पोषेण पोषेण समिषा इषामदेव मदेमेति मदेव यन्ते हे शुक्रतनोः तनोरिदम् इदम् वर्चः वर्चस्तया तया सम्भव भवभ्राजम् भ्राजम् गच्छ जूरसि असि धृता मनसा जुष्टा विष्णवे तस्यास्ते ते सत्यसवसः प्रसवे
सत्यसवस इति सत्या सवसः प्रसवे वाचः प्रसव इति प्रसवे वाचो यन्त्रम् यन्त्रमशीय अशीय स्वाहा स्वाहा शुक्रम् शुक्रमसि अस्यमृतम् अमृतमसि असि वैश्वदेवम् वैश्वदेवम् हविः वैश्वदेवमिति वैश्वदेवम् हविः सूर्यस्य सूर्यस्य चक्षुः चक्षुरा आरुहम् आरुहमग्नेः अग्नेरक्ष्णः अक्षः कनीनिका कनीनिका यत् यदेदशेभिः एदशेभिरीयसे ईयसे भ्राजमानः भ्राजमानो विपश्चिता विपश्चिता चित् चिदसि असि मना मनासि असि धीः धीरसि असि दक्षिणा दक्षिणासि असि यज्ञिया यज्ञियासि असि क्षत्रिया क्षत्रियासि अस्य दिदिः अदितिरसि अस्युभयतः शीर्ष्णि उभयतः शीर्ष्णि सा उभयतः शीर्ष्णेत्युभयतः शीर्ष्णि सारः नः सुप्राची सुप्राची सुप्रतीची सुप्राचीति सुप्राची सुप्रतीची सुप्रतीचीति सुप्रतीची सम्भव भवमित्रः मित्रस्त्वा त्वापदि पदिबध्नातु बध्नातु पूषा पूषाध्वनः अध्वनः पादु पात्विन्द्राय इन्द्रायाध्यक्षाय अध्यक्षायानु अध्यक्षायेत्यधि अक्षाय अनुत्वा त्वामाता माता मन्यता मन्यतामनो अनुपिता पितानो अनुभ्राता भ्राता सगर्भ्यः सगर्भ्योऽनु सगर्भ्य इति सगर्भ्यः अनुसखा सखा सयोध्यः सयोध्यः सा सयोध्य इति सयोध्यः सा देवी देवी देवम् देवमच्छ अच्छेहि इन्द्राय इन्द्राय सोमम् सोमगुम् रुद्रः रुद्रस्त्वा त्वा आवर्तयतु वर्तयतु मित्रस्य मित्रस्य पथा पथा स्वस्ति स्वस्ति सोमसखा सोमसखा पुनः सोमसखेति सोमसखा पुनरा एहि इहि सह सह रय्या रय्येति रय्या पश्यति अधिरुद्रा रुद्रासि अस्य विधिः अदितिरसि अस्यादित्या आदित्यासि अधिशुक्रा शुक्रासि असि चन्द्रा चन्द्रासि असि बृहस्पतिः बृहस्पतिस्त्वा त्वा सुम्ने सुम्ने रण्वतु रण्वतु रुद्रः रुद्रो वसुभिः वसुभिरा वसुभिरिति वसुभिः आशिकेतु चिकेतु पृथिव्याः पृथिव्यास्त्वा मूर्धन् मूर्धन्ना आदिघर्मि जिघर्मि देवयजने देवयजन इडाया देवयजन इति देवयजने इडाया पदे पदे घृतवती घृतवती स्वाहा घृतवतीति घृतवती स्वाहा परिलिखितम् परिलिखितगुं रक्षः
परिलिखितमिति परिलिखितम् रक्षः परिलिखिताः परिलिखिता अराधयः परिलिखिता इति परिलिखिताः अराधय इदमहम् अहगौ रक्षसः रक्षसो ग्रीवाः ग्रीवा अपि गृह्णामि गृह्णामि यः योऽस्मान् अस्मान् द्वेष्टि द्वेष्टियम् यञ्च च वयम् धिष्मः धिष्म इदमस्य अस्य ग्रीवाः ग्रीवा अपि गृह्णामि गृह्णाम्यस्मे अस्मे रायः अस्मे इत्यस्मे राजस्वे त्वे रायः त्वे इति त्वे राजस्तोते तोते रायः राजः सन्देवी देवी देव्या देव्योर्वश्या उर्वश्या पश्यस्व पश्यस्व त्वष्टिमती त्वष्टिमती ते सपेया सपेय सुरेताः सुरेतारेतः सुरेता इति सुरेताः रेतो दधाना दधाना वीरम् वीरम् विधेय विधेय तव सन्दृशि सन्दृशि मा सन्दृशीति सन्दृशि माहम् रायः रायस्पोषेण पोषेण वियोषम् योषमिति योषम् अगुंशुनाते ते अगुंशुः अगुंसः पृच्छताम् पृच्छताम् परुषा परुषा परुः परुर्गन्धः गन्धस्ते ते कामम् काममवतु अवतु मदाय मदाय रसः रसो अच्युतः अच्युतो मात्यः अमात्योऽसि असि शुक्रः शुक्रस्ते ते ग्रहः ग्रहोऽभि अभित्यम् त्यम् देवम् देवगुं सविकारम् सविकारपूर्ण्यो पूर्ण्यो कविक्रतुम् कविक्रतुमर्चामि कविक्रतुमिति कविक्रतुम् अर्चामि सत्यसमसम् सत्यसमसगं रत्नधाम् सत्यसमसमिति सत्यसमसम् रत्नधामभि रत्नधामिति रत्नधाम् अभिप्रियम् प्रियम् मदिम् मदिमूर्ध्वा ऊर्ध्वा यस्यामदिः अमदिर्भाः भा अदिद्युदते अदिद्युदत्सवीमणि सवीमणि हिरण्यपाणिः हिरण्यपाणिरमिमीत हिरण्यपाणिरिति हिरण्यपाणिः अमिमीत सुक्रतुः सुक्रतुः कृपा सुक्रतुरिति सुक्रतुः कृपा सुवः सुवरिति सुवः प्रजाभ्यस्त्वा प्रजाभ्य इति प्रजाभ्यः प्राणाय प्राणाय त्वा प्राणायेति प्राणाय त्वा व्यानाय व्यानाय त्वा व्यानायेति विअनाय त्वा प्रजाः प्रजास्त्वम् प्रजा इति प्रजाः त्वमनु प्राणिः अनिः प्रजाः प्रजास्त्वाम् प्रजा इति प्रजाः त्वामनु प्राणन्तु अनन्दित्यनन्तु सोमन्ते ते क्रीणामि क्रीणा
ऊर्जस्वन्तम् वयस्वन्तम् पयस्वन्तम् वीर्यावन्तम् वीर्यावन्तमभिमादिशाहम् वीर्यावन्तमिति वीर्यावन्तम् अभिमादिशाहगं शुक्रम् अभिमादिशाहमित्यभिमाति साहम् शुक्रम् ते शुक्रेण क्रीणामि चन्द्रम् चन्द्रेणामृतम् अमृतेन सम्यक्ते गोरस्मे अस्मे चन्द्राणि इत्यस्मे चन्द्राणि तपसस्तनोरसि असि प्रजापतेर्वर्णः प्रजापतेरिति प्रजापतेः वर्णस्तस्यास्ते सहस्रपोषम् पुष्यन्त्याः सहस्रपोषमिति सहस्रपोषम् पुष्यन्त्याश्चरमेण पशुना क्रीणाम्यस्मे अस्मे ते बन्धुर्मयि ते रायः शयन्तामस्मे ज्योतिः ज्योतिः सोमविक्रयिणि तमः सोमविक्रयिणीति सोमविक्रयिणि तमो मित्रो नः हे सुमित्रधा इन्द्रस्य सुमित्रधाः इन्द्रस्योरुमा विषदक्षिणम् दक्षिणभुषन्तम् पुषन्तज्ञस्योनः स्वानभ्राजान्धारे अन्धारे बम्भारे सुहस्तगृशानो सुहस्ते दिशो कृशानभेटे कृशानमिति कृशानो ये देवः सोमक्रयणास्तान् सोमक्रयणा इति सोमक्रयणाः तान् रक्षध्वम् मा वः दभन्निति दभन् उदायुषा आयुषा स्वायुषेदिषु आयुषा ओषधीनागुं रसेनोत्पर्जन्यस्य सुष्मेणोत् उदस्थामृतागुम् अन्वित्यनो पूर्वन्तरिक्षमनो अन्विः इत्यदित्याः अदित्याः सदोषि अस्य दित्याः सदः सदा आसीद शीदास्तभ्राद्या वृषभो अन्तरिक्षममिमीत वरिमाणम् पृथिव्या आसीदद्विश्वा भुवनानि सम्राट् सम्राडिति सम्राट् विश्वेत् इत्तानि
तानि वरुणस्य व्रतानि वनेषु अन्तरिक्षम् ददान वाजमर्वत्सु पयः अर्वत्सित्यर्वत्सु पयो अग्नियासु हृत्सु क्रतुम् वरुणो भिक्षुग्निम् दिवि सूर्यमदधात् सोममद्रौ जातवेदसम् जातवेदसमिति देवम् वहन्ति केतवः इति केतवः दृशे विश्वाय सूर्यमिति सूर्यम् उस्रावा इदम् धूर्षाः वनस्सु विदधूः अनश्रु अवीरहणौ ब्रह्मचोदनौ विद्यवीरहणौ ब्रह्मचोदनौ वरुणस्य ब्रह्मचोदनाविति ब्रह्मचोदनौ वरुणस्य स्कम्भनमसि वरुणस्य स्कम्भसर्जनमसि स्कम्भसर्जनमिति स्कम्भसर्जनम् असि प्रत्यस्थो वरुणस्य प्रत्यस्थ इति प्रतीहस्तः वरुणस्य पाशः पाश इति पाशः प्रत्यवस्व भुवस्पदे हरे विश्वान्यभिधामानि त्वा परिपरि विदत् परिपरीति विदन्मा त्वा परिपन्थिनो विदन् परिपन्थिन इति परिपन्थिनः विदन्मा त्वा वृका अघायवः अघायवो अघायव इत्यघायवः मा गन्धर्वो विश्वावसुः विश्वावसुरिति विश्वावसुः दघच्छेनः शेनो भूत्वा यजमानस्य नः नो गृहे देवैः सर्गस्कृतम् यजमानस्य स्वस्त्ययन्यसि स्वस्त्ययनीति स्वस्ति अयनि अस्यपि अगस्महि स्वस्तिगामनेहसम् स्वस्तिगामिति स्वस्तिगा अनेहसं येन विश्वाः परिद्विषः द्विषो वृणक्ति विन्दते वसु नमो मित्रस्य वरुणस्य चक्षसे महो देवाय तदृतम् सपर्यत दूरे दृशे देवजाताय दूरे दृश इति दूरे दृशे
पुत्राय पुत्राय सूर्याय सूर्याय षडुंसद वरुणस्य वरुणस्य स्कम्भनम् स्कम्भनमधि अधिवरुणस्य वरुणस्य स्कम्भदर्जनम् स्कम्भदर्जनमधि स्कम्भदर्जनमिति स्कम्भदर्जनम् अस्योन्मुक्तः उन्मुक्तो वरुणस्य उन्मुक्त इत्युन्मुक्तः वरुणस्य पाशः पाश इति पाशः अग्नेरादित्यम् आदित्यमधि अधिविष्णवे विष्णवे त्वा सोमस्य सोमस्यादित्यम् आदित्यमधि अधिविष्णवे विष्णवे त्वा आदिथेः आदिथेरादित्यम् आदित्यमधि अधिविष्णवे विष्णवे त्वा अग्नये त्वा रायस्पोषदावन्ने रायस्पोषदावन्ने विष्णवे रायस्पोषदावन्न इति रायस्पोषदावन्ने विष्णवे त्वा शेनाय शेनाय त्वा सोमभृते सोमभृते विष्णवे सोमभृते इति सोमभृते विष्णवे त्वा यागे ते धामानि धामानि हविषा हविषा यजन्ति यजन्ति ताते ते विश्वा विश्वा परिभूः परिभूरस्तु परिभूरिति परिभूः अस्तु यज्ञम् यज्ञम् गयस्पानः गयस्पानः प्रतरणः गयस्पान इति गयस्पानः प्रतरणः सुवीरः प्रतरण इति प्रतरणः सुवीरो वीरः सुवीर इति सुवीरः अवीरः अवीरहेत्यवीरः प्रचरा सोम सोमदुर्यान् दुर्यानदित्याः अदित्याः सदः सदोऽपि अस्य दित्याः अदित्याः सदः सदा श्रियकान्ताय कल्याणनिधये